विष्णवे नमः। श्मस्तभूतानामादिभूताय भूविते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ वैशम्पायन उवाच स्वाहा। ॐ श्रुत्वा धर्मानशेषेण पावनानि च सर्वस्य युधिष्ठिरः शान्तनो पुनरेवाभ्यभाषित। ॐ विष्णवे स्वाहा। ॐ युधिष्ठिर उवाच स्वाहा। किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तमकमर्चन्तः प्राप्नुर्मानवा शुभम्। ॐ विष्णवे स्वाहा। ॐ को धर्मः सर्वधर्माणां भवतः परमोऽवतः किं जपोन्मोचते जन्तु धर्मसंसारबन्धनात्। ॐ विष्णवे स्वाहा। ॐ भीष्म उवाच स्वाहा। ॐ जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ विष्णवे स्वाहा। ॐ तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायनस्त्वन्नमस्यं च यजमानस्तमेव च। ॐ विष्णवे स्वाहा। त्वम् अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षमस्त्वं नित्यं सर्वदुःखातिगो भवेत्। ॐ विष्णवे स्वाहा। मम ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं।